यज्ञमायजन्त देवाः देवा अयजन्तायजन्त देवा सानि तानि देवा अयजन्तायजन्त देवा सानि देवास्तानि तानि देवास्तानि धर्माणि तानि देवास्तानि धर्माणि तानि धर्माणि तानि धर्माणि प्रथमानि धर्माणि तानि धर्माणि प्रथमानि धर्माणि प्रथमान्यासन् प्रथमानि धर्माणि प्रथमान्यासन् प्रथमान्यासन् सन्निध्यासन् देहो हते ते हनाकं हते ते हनाकं हनाकं महिमानो नाकं हनाकं महिमानो नाकं महिमान सदन्द्र महिमानो नाकं महिमान सदन्द्र महिमानो सदन्त यत्र सदन्त महिमानो सदन्त यत्र पूर्वे यत्र पूर्वे यत्र पूर्वे साध्या पूर्वे यत्र पूर्वे साध्या पूर्वे साध्या सन्धि साध्या पूर्वे साध्या सन्धि साध्या सन्धि देवा सन्धि साध्या सन्धि देवा सन्धि देवा सन्धि देवा